ओम श्री गुरुभ्यो नमः। हरिः ओम। ओम नमो भगवते वासुदेवाय। ओम श्री कृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं द्वादशं दशकं वराहावतारवर्णनं भूम्युद्धरणवर्णनं च। स्वायम्भुवो मनुरथो जनसर्गशीलः दृष्ट्वा महीमसमये सलिले निमग्नाम् स्रष्टारमापशरणं भवदङ्घ्रिसेवा तुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजा सुजतिमयि अवनी निमग्नाखानं सरोजभव कल्पय तत्प्रजानाम् इत्येवमेव कथितो मनुना स्वयंभूः अम्भोरुहाक्ष तव पादयुगौ व्यचिन्तीत् हा हा विभो जलमहन्यपिबं पुरस्तादद्यापि मज्जति मही किमहं करोमि इत्थं त्वदङ्घ्रियुगलं शरणैर्यगतोऽस्य नासापुटा समुभवः शिशुकोलरूपी अङ्गुष्टमात्रवपुरुत्पतितः पुरस्ताद् भूयोऽथ कुम्भिसदृशः समजृम्भतात्वम् अभ्रेतदाविधमुदीक्ष्य भवन्तमुच्चैः विस्मेरतामिथिरगा सहसूनुभिः स्वैः कोऽसावचिन्त्य महिमा किटिरुत्थितो मे नासा पुटा किमुपवेदचितस्य माया इत्थौ विचिन्तयदिथा तरिशैलमात्रः सद्यो भवन् किल जगजितघोरघोरम् तन्ते निनादमुपकन्य जनस्तपस्थाः सत्यस्थिता शमुनयो नुनुवुर्भवन्तम् तत्स्तोत्रः शूलमुना परिनद्य भूयः तोयाशयं विपुलमूर्तिरवातरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधूतरोमा प्रोक्षिप्तवालधिरवाङ्मुखघोर घोनः तूर्णप्रदीनजलदः परिघूनदक्ष्णा स्तोत्रून्मुनिशिशिरयन्नवतेरितत्वम् अन्तर्जलं तदनु सङ्कुलनप्रचक्रं भ्राम्यत्तिमिङ्गिलकुलं विदुषोर्विमालम् आविश्य भीषणरवे नरसातलस्थाना कम्पयन् वसुमतीम् अगवेशयत्वम् दृष्ट्वा तदैत्यहतकेन रसातलान्ते संवेशितां झटिति कूटकिटिर्विभो त्वम् आपातुकान विगनय्य सुरारिखेटान् दंश्राङ्कुरेण वसुधामतथा सलीलम् अभ्युद्धरन्नथ धरान् दशनाग्रलग्नमुस्ताङ्कुराङ्कितैवाधिकपीवरात्मा उद्धूतघोरसलिले जलधेरुदञ्चन् क्रीडावराहवपुरीश्वर पाहि रोगात् इति श्रीमन्नारायणीये वराहावतारवर्णनं भूम्युद्धरणवर्णनं चेति द्वादशं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं वराहवतारवर्णनं भूम्युत्तरणवर्णनं च। स्वायम्भुवो मनुरथो जनसर्गशीलः दृष्ट्वा महीमसमये सलिले निमग्नाम् स्रष्टारमापशरणौ भवदङ्घ्रिसेवा तुष्टाश्रयं मुनिजनैः सह सत्यलोके कष्टं प्रजा सृजति मय्यव निर्निमग्ना स्थानं सरोजभव कल्पय तत्प्रजानाम् इत्येवमेष कथितो मनुषा स्वयंभूः अम्बोरुहाक्ष तव पादयुगौ व्यसिन्तीत् हा हा विभो जलमहन्यपिबं पुरस्तात् अद्याभिमज्जति मही किमहं करोमि इत्थं त्वदङ्घ्रियुगलं शरणैर्यदोऽस्य नासापुडा समभवः शिशुगोलरूपी अङ्गुष्टमात्रवपुरुत्पतितः पुरस्तात् भूयोदकुम्भिसदृशः समजृम्भतास्त्वम्
अभरे तथाविधमुदीक्ष्य भवन्तमुच्चैः विस्मेरधा विदिरघा सगशूनुभिस्वैः गोसावचिन्त्य महिमा किडुरुत्तिधो मे नासापुडात् किमु भवेत् अजितस्य माया इत्थं विचिन्त्य यदिधा तरिशैलमात्रः सद्यो भवन् किल जगर्दिदघोरघोरम् तन्ते निनादमुपकर्ण्य जनस्तपस्ताः सत्यस्तिदाश्च नुनुवुर्भवन्तम् तश्चोत्रहर्षुलमना परिणत्य भूयः तोयाशयौ विपुलमूर्तिरवातरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधूदरोमा प्रोक्षिप्तवालधिरवामुखघोरगोणः तूर्णप्रदीर्णजलदः परिपूर्णदक्ष्णा स्तोतृन्मुनीन् शिशिरयन्नवतेरिधत्तत्वम् अन्तर्जलन्तधनुसङ्कुलनक्रचक्रम् भ्राम्यत्तिमिङ्गिलकुलकलुषोर्मिमालम् आविश्य भीषणरवेण रसातलस्तान् आकम्भयन् वसुमतीमगवेशयस्त्वम् दृष्ट्वा दतैत्यककेन रसादलान्ते सौवेशितान् झटिति कूटकिडिर्विभो त्वम् आपातु कानविघ्नय्य सुरारिके खेडान् दंष्ट्राङ्कुरेण वसुधा मददा सलीलम् अभ्युत्तरं नततरां नशनाक्रलग्न मुस्ताङ्कुराङ्किदैवादिकबीवरात्मा उद्धूतघोरसलिला जलधेरुतञ्जन् क्रीडावराहवपुरीश्वर पाहि रोहात् इति श्रीमन्नारायणीये वराहवतारवर्णनं भूम्युत्तरवर्णनं चेति द्वादशं शतकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते। ओम श्री गुरुभ्यो नमः हरिः ओम। ओम नमो भगवते वासुदेवाय। ओम श्री कृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं द्वादशं दशकं वराहावतारवर्णनं भूम्युद्धरणवर्णनं च। स्वायंभुवो मनुरथो जनसर्गशीलः दृष्ट्वा महीमसमये सलिले निमग्ना स्रष्टारमाप शरणं भवदङ्घ्रिसेवा तुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजा सृजति मय्यवनिर्निमग्ना स्थानं सरोज भव कल्पय तत्प्रजाना इत्येवमेष कथितो मनुना स्वयंभूः अम्भोरुहाक्ष तव पादयुगौ व्यचिन्तीत्। हा हा विभो जलमहन्यपिबं पुरस्तात् अद्यापि मज्जति मही किमहं करोमि इत्थं त्वगङ्घ्रियुगलं शरणय्यतोऽस्य नासापुटा सम्भव शिशुस्फोलरूपी अङ्गुष्ठमात्रवपुरुत्पतितः पुरस्तात् भूयोऽथ पुंभिसदृशः समजृम्भथास्त्वम् अभ्रेतता विधमुदीक्ष्य भवन्तुमुच्चैः विस्मेरतां विधिरगात् सह सूनुभिस्वहैः कोसावचिन्त्य महिमा किटिरुत्थितो मे नासापुटत् किमु भवेदजितस्य माया इत्थ विचिन्तयति धातरि शैलमात्रः सद्यो भवन् किल जगर्जितघोरघोरम्
तन्ते निनादमुपकर्ण्य जनस्तपस्थाः सत्यस्थिताश्च मुनयो नुनुवुभर्वन्तं तस्तोत्र हर्षुलमनः परिणद्य भूयः तोयाशयौ विपुलमूर्तिरवातरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधूतरोमा प्रोक्षिप्तवालथिरवाङ्मुखघोरघोणः तूर्णप्रदीर्णजलदः परिघूर्णदक्ष्णा स्तोतॄन् शिशिरयन्नवतेरिथत्वम् अन्तर्जलन् तदनु सङ्कुलनक्रचक्रं भ्राम्यत्तिमिङ्गिलसुकुलं कलुषोर्मिमालम् आविश्य भीषणरवेण रसातलस्थान् आकम्पयन् वसुमतीमगवेशयस्त्वम् दृष्ट्वाथ दैत्यहतकेन रसातलान्ते संवेशितां झटिति कूटकिटिर्विभो त्वम् आपातुकान् विगणय्य सुरारिखेटान् द्रष्टाङ्कुरेण वसुधामदता सलीलम् अभ्युत्तरन्नथ थरान् दशनाग्रलग्नमुस्ताङ्कुराङ्कित इवाधिकपीवरात्मा उद्धूतघोरसलिलजलधेरुदञ्चन् क्रीडावराहवपुरीश्वर पाहि रोगात् इति श्रीमन्नारायणीये वराहावतारवर्णनं भूम्युद्धरणवर्णनं चेति 12 दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। हरिः ओम् श्री गुरुभ्यो नमः। ओम् नमो भगवते वासुदेवाय। ओम् श्री कृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् 12 दशकम् वराहवतारवर्णनम् भूम्योद्धारवर्णनम् च। स्वायम्भुवो मनरतो जनसर्गशीलो दृष्ट्वा महीमसमये सलिले निमग्नाम् स्रष्टारमापशरणम् भवदङ्घ्रिसेवा तुष्टाशयम् मुनिजनै सह सत्यलोके कष्टम् प्रजासृजति मय्यवनिर्निमग्ना स्थानम् सरोज भव कल्पय तत्प्रजानाम् इत्येवमेव गतितो मनुना स्वयम्भूरम्भोरुहाक्षतव पादयुगम् व्यचिन्तेत्। आह विभो जलमहम् न्यपिबम् पुरस्तात् अद्यापि मज्जति मही किमहम् करोमि इत्थम् त्वदङ्घ्रियुगलम् शरणम् यतोऽस्य नासापुटात् समभव शिशिकोलरूपी अङ्गुष्टमात्रवपुरत्पतितः पुरस्तात् भूयोदकुम्भि सदृश समजृम्बदास्त्वम् अभ्रे तथाविदमुदीक्ष्य भवन्तमुच्चैः विस्मेरताम् विदिरः सहसो निभेस्वैः कोऽसाविचिन्त्य महिमा कृटिरुत्थितो मे नासापुटात् किमु भवेदजिदस्य माया इत्थम् विचिन्तयदि धादर्शैलमात्रः सत्यो भवन् किल जगर्जित घोरघोरम् तम् ते निनादमुपकर्ण्य जनस्तपस्थाः सत्यस्य दाशमुनयो नुनुवोर्भवन्तम् तस्तोत्र हर्षुलमना परिणद्य भूयः तोयाशयम् विपुलमूर्तिरवातरस्त्वम् ऊर्ध्वप्रसारि परिधूम्र विधूतरोमा प्रोक्षिब्धवालदिरवाङ्मुहुघोरगोणः तूर्णप्रदीर्ण जलदः परिगूर्ण दक्ष्णा स्तोत्रोन्मुनिम् शिशिरयन्नवतेरितत्वम् अन्तर्जलम् तदनु सङ्कुलनक्रचक्रम् भ्राम्यद्दिमिङ्गिलकुलम् कलुषोर्मिमालम् आविश्य भीषणरवेन रसादलस्तान् आकम्पयन् वसुमती मगवेशयस्त्वम् दृष्ट्वा तदैत्यहतकेन रसातलान्ते संवेशिताम् झटिति कूटकिटिर्विभो त्वम् आपादुकान् विगणय्य सुरारिखेटान् दंष्ट्राङ्गुरेण वसुधा मददा सलीलम् अभ्युद्धरन्दनधराम् दशनाग्रलग्नमुस्ताङ्गुराङ्गित इवाधिकपीवरात्मा उद्धोदघोरसलिला जलधेरुदञ्जन् क्रीडावराहवपुरीश्वर पाहि रोगात् इति श्रीमन्नारायणीये वराहवतारवर्णनम् भूम्युद्धरवर्णनम् चेति 12 दशकम् समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते।
ओम नमो भगवते वासुदेवाय श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं द्वादशं दशकं वराह अवतार वर्णनं भूम्युद्धरण वर्णनं च। स्वायंभुवो मनुरथो जनसर्गशीलः दृष्ट्वा महीमसमये सलिले निमग्नां स्रष्टारमाप शरणं भवदङ्घ्रिसेवा तुष्टाश्रयं मुनिजनैः सह सत्यलोके कष्टं प्रजा सृजति वर्णिनिर्मग्नां स्थानं सरोजभव कल्पय तत्प्रजानाम् इत्येवमेव कथितो मनुना स्वयंभूः अम्बोरुहाक्ष तव पादयुगं व्यचिन्तीत्। हा हा विभो जलमहन्य बिम्बं पुरस्तात् अद्यापि मज्जति महि किमहं करोमि। इत्थं त्वदङ्घ्रियुगलं शरणय्यथोऽस्य नासापुटात् समभव शिशुकोलरूपी अङ्गुष्ठमात्रवपुरुत्पतितः पुरस्तात् भूयोत कुम्भी सदृशं समजृम्भतास्त्वम्। अभ्रे तथाविधमुदीक्ष्य भवन्तमुच्चैः विस्मेरतां विधिरगात् सहसूनुभिः स्वैः। कोसावचिन्त्य महिमा किटिरुत्थितो मे नासापुटात् किमु भवेदजितस्य माया। इत्थौ विचिन्त्यति धातरि शैलमात्रः सद्यो भवन् किल जगजर्चित घोरघोरम्। तन्ते निनादमुपकर्ण्य जनस्तपस्ताः सत्यस्थिताश्च मुनयो नुनुवुर्भवन्तम्। तत्रोस्तहर्षुलमनाः परिणध्य भूयः तोयाशयं विपुलमूर्तिरवातरस्त्वम्। ऊर्ध्वप्रसारी विधूतरोमा प्रोक्षिप्तवालधिरवाङ्मुख घोरघोणः तूर्णप्रदीर्णजलदः परिघूर्णदक्षिणा स्तोतृन्मुनीन् शिशिरयन्नवतेरितत्वम्। अन्तर्जलन्तदनु सङ्कुलनक्रचक्रं भ्राम्यत्तिमिङ्गिलकुलं कलुषोर्मिमालम् आविश्य भीषणरवेण रसातलस्तान् आकम्पयन् वसुमतीमकवेशयस्त्वं। दृष्ट्वा तदैत्यहतकेन रसातलान्ते संवेशिताञ्झटिति किटीविर्भो त्वम्। आपातु कानविगणय्य सुरारिखेटान् दंष्ट्राङ्कुरेण वसुधा मतधा सलीलम्। अभ्युद्धरन्नत धरान्तशनाग्रलग्ना मुस्ताङ्कुराङ्कित इवादि कपीवरात्मा उद्धूत घोरसलिला जलरेरुदञ्चन् क्रीडा वराह वपुरीश्वर पाहि रोगात्। इति श्रीमन्नारायणीये वराह अवतार वर्णनं भूम्युद्धार वर्णनं चेति द्वादशं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। ओम श्री गुरुभ्यो नमः। ओम हरि ओम श्री परमात्मने नमः। ओम कृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं द्वादशं दशकं वराहावतार वर्णनं भूम्युद्धरण वर्णनं च। स्वायंभुवो मनुरतो जनसर्गशीलः दृष्ट्वा महीमसमये सलिले निमग्नां स्रष्टारमाप शरणं भवदङ्घ्रिसेवा तुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजा सृजति मय्यवनिर्निमग्ना स्थानं सरोजभव कल्पय तत्प्रजानाम्। इत्येवमेव कथितो मनुना स्वयंभूः अम्बोरुहाक्ष तव पादयुगौ व्यचन्तीत्। हा हा विभो
न्यपिभं पुरस्तात् अद्यापि मज्जति मही किमहं करोमि इत्तन्वदङ्घ्रियुगलं शरणय्यतोऽस्य नासापुटात् समभवत् शिशुकोलरूपी अङ्गुष्टमात्रवपुरत्पतितः पुरस्तात् भूयोत कुम्भिसदृशः समजृम्भतस्त्वम् अभ्रेतताविदमुदीक्ष्य भवन्तमुच्चैः विस्मेरतां विधिरगात् सहसूनुभिस्वैः कोसावचिन्त्य महिमा कितिरुद्दितो मे नासापुटात् किमु भवेत् अजितस्य माया इत्थौ विचिन्तयति धातरि शैलमात्रः सद्यो भवन् किल जगर्जितघोरघोरम् तन्ते निनादमुपकर्ण्य जनस्तपस्ताः सत्यस्थिताश्च मुनयो नुनुरुद्भवन्तम् तत्स्तोत्रहर्षुलमनः परिणद्य भूयः तोयाशयौ विपुलमूर्तिरवातरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधूतरोमा प्रोक्षिप्तवालधिरवाग्मुखघोरगोणः चूर्णप्रदीर्णजलदः परिगूर्णदक्ष्णा स्तोत्रोन्मुनीन् शिशिरयन्नवतेरिथत्वम् अन्तर्जलन्तदनुसङ्कुलनक्रचक्रम् भ्राम्यत्तिमिङ्गिलकुलम् कलुषो विमालम् आविश्य भीषणरवेण रसातलस्तान् आकम्पयन् वसुमती मगवेशयस्त्वम् दृष्ट्वा तदैत्यहतकेन रसातलान्ते संवेशिताञ्जटिकूटकिटिर्विभो त्वम् आपातुकान् विगणय्य सुरारिकेटान् द्रंष्टाकुरेण वसुधामदधा सलीलम् अभ्युद्धरन्नतधरां दशनाग्रलग्ना मुस्ताङ्कुराङ्कितैवादिकपीवरात्मा उद्धूतघोर सलिलाज्जलधेरुदं चन् क्रीडावरावपुरीश्वर पाहि रोगात् इति श्रीमन्नारायणीयं वराहवतारवर्णनं भूम्युद्धरणवर्णनं चेति द्वादशं दशकं समाप्तम् नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते ॐ नमो भगवते वासुदेवाय ॐ श्रीकृष्णाय परब्रह्मणे नमः ॐ नमो भगवते वासुदेवाय ॐ श्रीकृष्णाय परब्रह्मणे नमः अथ श्रीमन्नारायणीयम् द्वादशकं दशकं वराहवतारवर्णनं विमुद्धरणवर्णनं च स्वयंभूर्मनुरतो जनसर्गशीलः दृष्ट्वा महीमसमये सलिले निमग्नं स्रष्टारमापशरणं भवदङ्घ्रिसेवा तुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजा सृजति मय्यव निर्निमग्ना स्थानं सरोजभव कल्पय तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयंभूः अम्बोरुहाक्षव पादयुगं व्यचिन्तेत् आहा विभो जलमहं न्यपिबं पुरस्तात् अद्यापि मज्जति मही किमहं करोमि इत्थं त्वदङ्घ्रियुगलं शरणय्यतोऽस्य नासापुटात् समभवत् शिशकोलरूपी अङ्गुष्टमात्र उपरुत्पतितः पुरस्तात् भूयोत्त कुम्भिसदृशः समजृम्भतास्त्वम् अभ्रे तथाविधमुदीक्ष्य भवन्तमुच्चैः विस्मेरितां विधिरगात् सहसूनुभिस्वैः कोसावचिन्त्य महिमा किटिरुत्थितो मे नासापुटात् किमु भवेदजितस्य माया इत्थं विचिन्तयति धातरि शैलमात्रः सद्यो भवन् किल जगज्जितघोरघोरम्। तन्ते निनादमुपकर्ण्य जनस्तपस्थाः
सत्यस्थिताश्च मुनयो नुनुवुर्भवन्तम् तस्तोत्रहर्षुलमनाः परिणद्य भूयः तोयाशयं विपुलमूर्तिरवातरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधूतरोमा प्रोक्षिप्तवालधिरवाङ्मुखघोरगोणः तूर्णप्रदीर्ण जलदः परिगूर्ण दक्ष्णा स्तोत्रोन्मुनीन् शिशिरयन्नवतेरितत्वम् अन्तर्जलं तदनु सङ्कुलनक्रचक्रम् भ्राम्यत्तिमिङ्गिलकुलं कलुषोर्मिमालम् आविश्य भीषणरवेण रसातलस्थान् आकम्पयन् वसुमती मगवेशयस्त्वं दृष्ट्वा तदैत्यदहतकेन रसातलान्ते संवेशितां झटिति कूटकुटिर्विभो त्वम् आपातुकान विगणय्य सुरारिखेटं दंष्ट्राङ्कुरेण वसुधा मददा सलीलम् अभ्युद्धरन्नतधरां दशनाग्न लग्न मुस्ताङ्कुराङ्कित इवादिकपीवरात्मा उद्धूत घोर सलिलाज्जलधेरुदञ्चन् क्रीडावराहवपुरीश्वर पाहि रोगात् इति श्रीमन्नारायणीये वराहावतारवर्णनं भूमुद्धरवर्णनं चेति नाम 12 दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयं 12 दशकं वराहावतारवर्णनं भूम्युद्धरणवर्णनं च स्वायम्भुवो मनुरथो जनसर्गशीलः दृष्ट्वा महीमसमये सलिले निमग्नाम् स्रष्टारमापशरणं भवधङ्घ्रिसेवात् उष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजा सृजति मय्यवनिर्निमग्ना स्थानं सरोज भव कल्पय तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयं भूगो अम्बोरुहाच्च तव पादयुगौ व्यचिन्तेत् हा हा विभो जलमहन्यपिबं पुरस्तात् अद्याभिमज्जति मही किमहं करोमि इत्थं त्वदङ्घ्रियुगलं शरणय्यतोऽस्य नासापुटात् समभव शिशुकोलरूपे अङ्गुष्टमात्र वपुरत्पतितः पुरस्तात् भूयोऽथ कुम्भिसदृशः समजृम्भथास्त्वम् अभ्रे तथा विधमुदीक्ष्य भवन्तमुक्षैः विस्मेरता विधिरगात् सकसूनिभिः स्वैः कोऽसावचिन्त्य महिमा किटिरुत्थितो मे नासापुटात् किमु भवेदचितस्य माया इत्थौ विचिन्तयति धातरि शैलमात्रः सद्यो भवत् किल जगज्जिथ घोरघोरम् तन्ते निदानमुपकर्ण्य जनस्तपस्थाः सत्यस्थिताश्च मुनयो नुनुवुर्भवन्तम् तत्स्तोत्रहर्षूलमनाः परिणद्य भूयस्तोयाशयौ विपुलमूर्तिरवादरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधूतरोमा प्रोत्क्षिप्तबालधिरवाङ्मुखघोरघोनः तूर्णप्रदीर्ण जलतः परिघूर्ण दक्षिणा स्तोत्रोन्मुनीन् शिशिरयन्नवतेरितत्वम् अन्तर्जलं तदनु सङ्कुलनक्रचक्रम् भ्राम्यत्तिमिङ्गिलकुलं कलुषोर्मिमालम् आविश्य भीषणरवेण
रसातलस्थान् आकम्पयन् वसुमती महद्वेषयन् यस्त्वम् दृष्ट्वाथ दैत्यहतकेन रसातलान्ते सवेशितान् झटिति कूटकिटीर्थ विभो त्वम् आपातुकान् विगणय्य सुरारिखेटान् दंष्टाङ्कुरेण वसुधा मदधा सलीलम् अभ्युद्धरन् नथदरान् दशनाग्रलग्न मुस्ताङ्कुराङ्कित इवाधिकपीवरात्मा उद्धूत घोरसलिला जलते जलधे पृतञ्जन् क्रीटा वराहवपुरीश्वर पाहि रोगान् इति श्रीमन्नारायणीये वराहवतार वर्णनम् भूम्युद्धरण वर्णनं चेति 12 दशकं समाप्तम्। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। ॐ श्री गुरुभ्यो नमः। ॐ नमो भगवते वासुदेवाय। ॐ श्री कृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं 12 दशकं वराहवतार वर्णनं भूमियुद्धधरण वर्णनं च। स्वायाम्भुवो मनुरतो जनसर्गशीलः दृष्ट्वा महीमसमये सलिले निमग्नाम् स्रष्टारमापशरणं भवतङ्घ्रिसेवा दुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजा सृजति मय्यव निर्निमग्नास्थानं सरोज भव कल्पय तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयं भूः अम्बोरुहाक्ष तव पादयुगं व्यचिन्तेत्। हा हा आहा विभो जलमगन्य विभं पुरस्तात् अत्याभिमज्जति मही किमहं करोमि इत्थं त्वदङ्घ्रियुगल शरणय्यतोऽस्य नासापुटात् समभवत् शिशुकोलरूपी अङ्गुष्टमात्रवपुरितस्फुरस्तात् भूयोत कुम्भिसदृशः समजृम्भदास्मि अब्रे तथाविधमुदीक्षय भवन्तमुच्चैः विश्वेतराव विधिरगात् सहस्र सूनुभिस्वैः कोसावचिन्त्य महिमा किटिरुन्धीर्दो मे नासापुटात् किमु भवेत् जितस्य माया इत्थं विचिन्त्य यति धातरि शैलमात्रः सत्यो भवन् किल जगज्जित घोरघोरम् तन्ते निनादमुपकर्णय जनस्तपस्ताः सत्यस्थिताश्य मुनयोनुर्भवन्तम् तस्तोत्र हर्षुलमना परिणत्य भूयः स्तोयाशयौ विपुलमूर्तिरवातरस्त्वम् उद्भव प्रसारि परिधूम्र विधूतरोमा प्रोक्षिप्त वालधिरवाङ्मुख घोर गोणग तोर्ण प्रदीर्ण जलतौ परिगूर्ण दक्षिणा स्तोत्रोन्मुनीन् शिशिरयन्नवतेरि तत्त्वम् अन्तर्जलन् तदनु सङ्कुलनक्रचक्रम् भ्राम्यत्
तिमिङ्गिलकुलङ्कलुषमालम् आविश्य भीक्षणरवेण रसादलन्ता आगम्यन् वसुमती मखवेशयस्त्वम् दृष्ट्वा दैत्यहतकेन रसातलान्ते संवेशितां झटितकूटकिटिर्विभो त्वम् आपादकानविगणय्य आपादकानविगणय्य सुरारिकेटा दंष्ट्राङ्कुरेण वसुधा मदता सलीलम् अभ्युत्तरन्नथरां दशनाग्रलग्न मुस्ताङ्गुराङ्गित इवाधिकवीवरात्मा उद्धूत घोर सलिला जलतेरुदञ्जन् क्रीटावरागवरीश्वर पागिरोगात् इति श्रीमन्नारायणीये वराहवतार वर्णनं भूमियुद्धवर्णनं चेति द्वादश दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते ॐ श्री गुरुभ्यो नमः ॐ नमो भगवते वासुदेवाय ॐ श्री कृष्णाय परब्रह्मणे नमः अथ श्रीमन्नारायणीयं द्वादशं दशकं वराहवतारवर्णनं भूम्युद्धारवर्णनं च स्वायम्भुवो मनुरथो जनसर्गशीलः दृष्ट्वा महीमसमये सलिले निमग्नां स्रष्टारमापशरणं भवदङ्घ्रिसेवा तुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजा सृजति मय्यवनिर्निमग्ना स्थानं सरोज भव कल्पय तत्र तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयंभूः अम्भोरुहाक्ष तव पादयुगौ व्यचिन्तीत् हा हा विभो जलमहन्यपिबं पुरस्तात् अद्यापि मज्जति मही किमहं करोमि इत्थं त्वदङ्घ्रियुगलं शरणैयतोऽस्य नासापुटा समभव शिशुकोलरूपी अङ्गुष्ठमात्र वपुरुत्पतितः पुरस्तात् भूयोऽथ कुम्भिसदृशः समजृम्भथास्त्वम् अभ्रे तथा विधमुदीक्ष्य भवन्तमुच्चैः विस्मेरतां विधिरगात् सहसूनुभिः स्वैः कोऽसावचिन्त्य महिमातिरुत्थितो मे नासापुटात् किमु भवेज्जित नासापुटात् किमु भवेदजितस्य माया इत्थौ विचिन्तयति धातरी शैलमात्रः सद्यो भवन् किल जगर्जित घोर घोरं तन्ते निनादमुपकर्ण्य जनस्तपस्थाः सत्यस्थिताश्च मुनयो नुनुवुर्भवन्तं तत्स्तोत्रहर्षुलमनाः परिणद्य भूयः तोयाशयौ विपुलमूर्तिरवातरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधूतरोमा प्रोक्षिप्तवालधिरवाङ्मुखघोरघोणः पूर्णप्रदीर्णजलदः परिघूर्णदक्ष्णा स्तोतॄन्मुनीन् शिशिरयन्नवतेरिथत्वम् अन्तर्जलं तदनु सङ्कुलनक्रचक्रं भ्राम्यत्तिमिङ्गिलकुलं कलुषोर्मिमालम् आविश्य भीषणरवेण रसातलस्थान् आकम्पयन् वसुमती मगवेशयस्त्वं दृष्ट्वा थ दैत्यहतकेन रसातलान्ते संवेशितं झटिति कूटकिटीर्विभो त्वम् आपातुकान् विगणय्य सुरारिखेटान् दंष्ट्राङ्कुरेण वसुधा मदधा सलीलम्
अभ्युद्धरन्नथ धरां दशनाग्रमलग्नमुस्ताङ्कुराङ्गित इवाधिकपीवरात्मा उद्धूतघोरसलिलज्जलधेरुदञ्जन् क्रीडावराहवपुरीश्वरः पाहि रोगात् इति श्रीमन्नारायणीये वराहावतारवर्णनं भूम्युद्धरणवर्णनं चेति द्वादशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। ॐ श्री गुरुभ्यो नमः। हरिः ॐ। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं द्वादशं दशकं वराहावतारवर्णनं भूम्युद्धरणवर्णनं च। स्वायम्भुवो मनुरथो धनसर्गशीलः दृष्ट्वा महीमसमये सलिले निमग्नां स्रष्टारमापशरणं भवदङ्घ्रिसेवा तुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजा सृजति मय्यव निर्निमग्ना स्थानं सरोज भव कल्पयत् प्रजानाम् इत्येवमेष कथितो मनुना स्वयंभूः अम्भोरुहाक्ष तव पादयुगं व्यचिन्तीत्। आहा विभो जलमहन्यपिबं पुरस्तात् अद्यापि मज्जति मही किमहं करोमि। इत्थं त्वदङ्घ्रियुगलं शरणं गतोऽस्य नासापुटा समभव शिशुकोलरूपी अङ्गुष्ठमात्रवपुर पतितः पुरस्तात् भूयोऽथ कुम्भिसदृशः समजृम्भतास्त्वम्। अभ्रे तथाविधमुदीक्ष भवन्तमुच्चैः विस्मेरतां विधिरगात् सहसूनुभिः स्वैः कोसावचिन्त्य महिमा कीर्तिरुत्थितो मे नासापुटा किमु भवेत् अजितस्य माया। इत्थं विचिन्तयति धातरि शैलमात्र सद्यो भवन् किल जगज्झित घोर घोरम्। तन्ते निनादमुपकर्ण्य जनस्तपस्थास् सत्यस्थिता शमुनयो नुर्भवन्तम्। तस्तोत्र हर्षमना परिणद्य भूयः तोयाशय विपुलमूर्तिरवातरस्त्वम्। ऊर्ध्व प्रसारि परिधूम्र विधूत रोमा प्रोक्षिप्तवालदिरवाङ्मुख घोर घोणः तूर्णप्रदीन जलद परिघूण दक्ष्णा स्तोतॄन् शिशिरयन्नवतेरितत्वम्। अन्तर्जलं तदनु सङ्कुलनक्रचक्रं भ्यामत्तिमिङ्गिलकुलं कलुषोर्मिमालम् आविश्य भीषणरवेण रसातलस्थान् आकम्पयन् वसुमती मगवेशयस्त्वम्। दृष्ट्वाथ दैत्यहतकेन रसातलान्ते सम्भेषिताञ्झटिति कूटकिटिर्विभो त्वम्। आपातुकान विगणय्य सुरारिखेटान् दंष्ट्राकुरेण वसुधा मदधा सलीलम्। अभ्युद्धरन्नथ दरान् दशनाग्रलग्ना मुक्ताङ्कुराङ्कित कपीवरात्मा उद्धूत घोर सलिला जलधेरुदं चन् क्रीडावराहवपुरीश्वर पाहि रोगात्। इति श्रीमन्नारायणीये वराहावतारवर्णनं भूम्युद्धरवर्णनं च द्वादशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। ॐ श्री गुरुभ्यो नमः। ॐ नमो भगवते वासुदेवाय श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं द्वादशं दशकं श्रीवराहवतारवर्णनं भूम्युद्धरणवर्णनं च। स्वायम्भुवो मनुरथो जनसर्गशीलः
दृष्ट्वा महीमसमये सलिले निमग्नाम् षष्ठारमापशरणं भवदङ्घ्रिसेवा तुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजासु यदि मय्यव निर्निमग्ना स्थानं सरोज भव कल्पय तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयंभूः अम्बोरुहाक्षतव पाद युगौ व्यचन्तीद् हा हा विभो जलमहं न्यबिभं पुरस्तादत्याभिमज्जति मही हिमहं करोमि इत्थं त्वदङ्घ्रियुगलं शरणय्यतोऽस्य नासापुटात् समभवत् शिशुकोलरूपी अङ्गुष्ठमात्रवपुरुत्पतितः पुरस्ताद् भूयोत कुम्भि सदृशः समजृम्भतास्त्वम् अभ्रे तथा विधमुदीक्ष्य भवन्तमुच्चैः विस्मेरतौ विधिरगात् सहसूनुभिः स्वैः कोसावचिन्त्य महिमा किटिरुत्थितो मे नासापुडात् किमु भवते नासापुडात् किमु भवेत् जितस्य माया इत्थौ विचिन्तयति धातरि शैलमात्रः सत्यो भवन् किल जगज्जितघोरघोरम् तन्ते निनातमुपकर्ण्य जनस्तपस्थाः सत्यस्थिताश्च मुनयो नुनुबुर्भवन्तम् तत्स्तोत्रहर्षुमलना परिणत्य भूयः स्तोयाशयौ विपुलमूर्तिरवातरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधूतरोमा प्रोक्षिप्तवालतिरवाङ्मुखघोरघोणः तूर्णप्रदीर्णजलतः परिपूर्णदक्ष्णा स्तोत्रोन्मुनिञ्चिशिरयन् नवतेरितत्वम् अन्तर्जलन्तदनुसङ्कुलनक्रचक्रम् भ्राम्यत्तिमिङ्किलकुलं कलुषोर्मिमालम् आविश्य भीषणरवेण रसादलन्तात् आकम्पयन् वसुमतीम कवेशयस्त्वम् दृष्ट्वा दैत्यहतकेन रसातलान्ते सव्वेशिताञ्जटिति कूडकिटिर्विभो त्वम् आपातुकान् विकर्णय्य सुरारिकेटान् तं श्राङ्गुरेण वसुधामदधा सलीलम् अप्युत्तरन्न ततरां दशनाक्रलग्नस्मुस्ताङ्गुराङ्गिदैवाति कपीवरात्मा उद्धूतघोरसलिला जलतेरुतञ्जन् क्रीडावराक वपुरीश्वर पाहि रोगात् इति श्रीमन्नारायणीये वराह अवतार वर्णनं भूम्युद्धरण वर्णनं चेति द्वादशं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते। ओम श्री गुरुभ्यो नमः। ओम श्री कृष्णाय परब्रह्मणे नमः। ओम नमो भगवते वासुदेवाय। अथ श्रीमन्नारायणीयं द्वादशं दशकं श्रीवराहवतारवर्णनं भूमि
सत्यवर्णनं च स्वायम्भुवो मनुरथो जनसर्गशीलः दृष्ट्वा महीमसमये सलिले निमग्नां स्रष्टारमापचरणं भवदङ्घ्रिसेवा दुष्टाशयं मुनिजनैः सगसत्यलोके कष्टं प्रजा सृजति मय्यव निमग्ना स्थानं सरोज भव कल्पय तत्प्रजानाम् इत्येवमेव गदितो मनुना स्वयंभूः अम्बोरुहाक्ष तव पादयुगौ व्यचिन्तीत काहा विभो जलमकन्यपिबं पुरस्तात् अत्याभिमज्जति मही किमहं करोमि इत्थं त्वदङ्घ्रियुगलं शरणं यतोऽस्य नासापुडात् समभव शिशिकोलरूपी अङ्गुष्टमात्रवपुरि कथितः पुरस्तात् भूयोत समजृम्भदास्त्वम् अप्रेतताविदमुदीक्ष्य भवन्तमुच्चैः विस्मेरतां विधिरकाचकसूनुभिः स्वैः कोसावचिन्त्य महिमा किटिरुत्थितो मे नासापुडात् किमु भवेदजिदस्य माया इत्थौ विचिन्तयति धातरि शैलमात्रग सत्यो भवन् किल जगजितघोरघोरम् तन्ते निनादमुपकर्ण्य जनस्तपस्ताः सत्यस्थिताशमुनयो नुनुर्भवन्तम् सस्तोत्रः शुलमनाः परिणत्य भूयः तोयाशयौ विपुलमूर्तिरवातरस्त्वम् ऊर्ध्वः प्रसारि परिधूम्रविधूतरोमा प्रोक्षिप्तवालधिरवाङ्गमुखः कोरकोणः तूर्णप्रधीन जलधः परिपूर्ण दक्ष्णा स्तोतृन्मुनीन् शिशिरयन्नवतेरितत्वम् अन्तर्जलन् तदनु सङ्कुलनक्रचक्रम् भ्राम्यत्तिमिङ्गिलकलम् कलुषोमिमालम् आविश्य भीक्षणरवेण रसातलस्थान् आकम्पयन् वसुमती मगवेशयस्त्वम् दृष्ट्वा दैत्यगदर्केन रसातलान्ते सौवेशिधान् जडिति कूड किडीर्विभो त्वम् आपादुकान् विगणय्य सुरारिखेडान् दंशाङ्कुरेण वसुधाम तथा सलीलम् अभ्युत्तरत्नतरान् दशनाक्रलन्नक मुस्ताङ्कुराङ्गिदैवाधिकबीभरात्मा उद्धूतघोरसलिला जलतेरुदञ्जन् क्रीडावरागवपुरीश्वर पागिरोगात् इति श्रीमन्नारायणीये वरागवतारवर्णनं भूम्युत्तरवर्णनं चेति द्वादशं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते ओम नमो भगवते वासुदेवाय। ओम श्री कृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं द्वादशं दशकं वराहावतारवर्णनं भूम्युद्धधर्मवर्णनं च स्वायम्भुवो मनुरथो जनसर्गशीलः दृष्ट्वा महीमसमये सलिले निमग्नां स्रष्टारमापशरणं भवदङ्गिरिसेवा दुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजा सृजति मय्यमनिर्निमग्ना स्थानं सरोज भव कल्पयत् तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयंभूः अम्बोरुहाक्ष तव पादयुगौ व्यचिन्तीत् आहा विभो जलमहन्यबिभं पुरस्तात् अद्याभिमज्जति मही किमहं करोमि
इत्तन्त्वतङ्करियुगलं शरणय्यतोऽस्य नासापुटात् समभवः शिशुकोलरूपी अङ्गुष्टमात्रबभुरुत्पतितः पुरस्तात् भूयोऽधकुम्भिसदृजः समजृम्भदास्त्वम् अभ्रे तथा विधमुदीक्ष्य भवन्तमुच्चैः विस्मेरतां वितिरकात्सग शृणुभिस्वैः कोशावचिन्त्य महिमा गिरिरुत्थितो मे नासापुटात् किमु भवेददिदस्य माया इत्थौ विचिन्तयति धातरि शैलमात्रः सत्यो भवन् किल जगर्जितघोरघोरम् तन्ते निनाथमुपकर्ण्य जनस्तपस्ताः सत्यस्थिताताश्च मुनयोऽनुगूर्भवन्तम् तत्सोऽत्र हर्षुलमनाः परिणत्य भूयः तोयाशयौ विपुलमूर्तिरवातरस्त्वम् ऊर्ध्वप्रचारि परिधूम्रविधूतरो मा प्रोक्षिप्तवालातिरवाङ्मुखघोरघोनः तूर्णप्रतीर्णजलतः परिपूर्णदक्ष्णा स्तोत्तरुन्मुनीन् शिशिरयन्नवतेरितत्वम् अन्तर्जलं तदनुषङ्गुलनक्रचक्रम् प्राम्यत्तिमिङ्गिलकुलं कलुषोऽमिमालम् आविश्य भीषणरवेन रसातलस्तान् आकम्पयन् वसुमतिमहवेशयस्त्वम् दृष्ट्वा दैत्यहतकेन रसातलान्ते संवेशिताञ्जलिति गूढकिटिर्विभोत्वम् आपातुकानविकणय्य शुरारिकेठान् तं श्राङ्कुरेण वसुधामतता सलीलम् अभ्युत्तरन्नततरान्तशाणाग्रलग्नमुस्ताङ्गुराङ्कितैवादिकपीवरात्मा उद्धूतघोरसलिलाज्जलतेरुदञ्छन् किरीटावरागवपुरीश्वर पाकिरोहात् इति श्रीमन्नारायणीये वराहावतारवर्णनम् भूम्युधधर्मवर्णनं चेति द्वादशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते ॐ श्री गुरुभ्यो नमः। ॐ नमो भगवते वासुदेवाय। ॐ श्री कृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं द्वादशं दशकं वराहावतारवर्णनं भूम्युद्धरणवर्णनं च। स्वायम्भुवो मनुरथो जनसर्गशीलः दृष्ट्वा महीमसमये सलिले निमग्नां स्रष्टारमापशरणं भवदङ्घ्रिसेवातुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजा सृजति मय्यवनिर्निमग्ना स्थानं सरोजभव कल्पय तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयंभूः अम्भोरुहाक्ष तव पादयुगौ व्यचिन्तीत् हा हा विभो जलमहन्यपिबं पुरस्तात् अद्यापि मज्जति मही किमहं करोमि इत्थं त्वदङ्घ्रियुगलं शरणय्यतोऽस्य नासापुटात् समभवः शिशुकोलरूपी अङ्गुष्ठमात्रवपुरुत्पतितः पुरस्तात् भूयोऽथ कुम्भिसदृशः समजृम्भतास्त्वम् अभ्रे तथाविधमुदीक्ष्य भवन्तमुच्चैः विस्मेरता विधिरगात् सह सूनुभिः स्वैः
कोऽसावचिन्त्य महिमा किटिरुत्थितो मे नासापुटात् किमु भवेदति तस्य माया इत्थौ विचिन्तयति धातरि शैलमात्रः सद्यो भवन्खिल जगर्जितघोरघोरम् सन्ते निनादमुपकर्ण्य जनस्तपस्थाः सत्यस्थिताश्च मुनयो नुनुवुर्भवन्तम् तत्स्तोत्रहर्षुलमनाः परिणध्य भूयः तोयाशयौ विपुलमूर्तिरवातरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधूतरोमा प्रोत्क्षिप्तवालधिरवाङ्मुखघोरघोणः पूर्णप्रदीर्णजलदः परिघूर्णदक्ष्णा स्तोत्रोन्मुनीन् शिशिरयन्नवतेरिथत्वम् अन्तर्जलन्तदनुसङ्कुलनक्रचक्रम् भ्राम्यत्तिमिङ्गिलकुलं कलुषोर्मिमालम् आविश्य भीषणरवेण रसातलस्थान् आकम्पयन् वसुमतीमगवेशयस्त्वम् दृष्ट्वाथ दैत्यहतकेन रसातलान्ते संवेशितान् झटिति कूटकिटिर्विभो त्वम् आपातुकानविगणय्य सुरारिखेटान् दंष्ट्राङ्कुरेण वसुधा मदधासलीलम् अभ्युद्धरन्नथ गधरान् दशनाग्रलग्नमुस्ताङ्कुराङ्कित इवाधिकपीवरात्मा उद्धूतघोरसलिला जलधेरुदञ्चन् क्रीडावराहवपुरीश्वर पाहि रोगात् इति श्रीमन्नारायणीये वराहवतारवर्णनं भूम्युद्धरणवर्णनं चेति 12 दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। ॐ श्री गुरुभ्यो नमः। ॐ नमो भगवते वासुदेवाय। ॐ श्री कृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् 12 दशकं वराहावतारवर्णनम् भूम्युक्तरवर्णनं च स्वायंभुवो मनुरथो जनसर्गशीलः दृष्ट्वा महिमसमये सलिले निमग्नां स्रष्टारमापशरणं भवदङ्घ्रिसेवात् तुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजा सृजति मय्यव निर्निमग्ना स्थानं सरोज भव कल्पय तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयंभूः अम्भोरुहाक्ष तव पादयुगं व्यचिन्तीत् आहा विभो जलमहन्यपिबं पुरस्तात् अद्यापि मज्जति मही किमहं करोमि इत्थं त्वदङ्घ्रियुगलं शरणय्यतोऽस्य नासापुटा समभव शिशुकोलरूपी अङ्गुष्ठमात्रवपुरत्पतितः पुरस्ताद् भूयोऽथ कुम्भिसदृशस्रमजृम्भतास्त्वम् अभ्रे तथा विधमुदीक्ष्य भवन्तमुच्यैः विस्मेरताः विधिरगाः सहसूनुभिः स्वैः कोऽसावचिन्त्य महिमा किटुरुत्थितो मे नासापुटात् किमु भवेदचितस्य माया इत्थौ विचिन्तयति धातरि शैलमात्रः सद्यो भवन् किल जगर्जित घोरघोरम् तन्ते निनादमुपकर्ण्य जनस्तपस्थाः सत्यस्थिताश्च मुनयोर्नुनुहुर्भवन्तम् तत्स्रोत्रहर्षुलमनाः परिणद्य भूयः तोयाशयौ विपुलमूर्तिरवातरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधूनरोमा प्रोक्षिप्तवालधिरान्मुखघोरघोणः तूर्णप्रदीर्णजलदः परिघूर्णदक्ष्णा स्तोत्रोन्मुनीन् शिशिरयन्नवतेरितत्वम् अन्तर्जलन्तदनुसङ्कुलनः
भ्राम्यत्तिमिङ्गिलकुलङ्कलशोर्मिमालम् आविश्य भीषणरवेण रसातलस्थान् आकम्पयन् वसुमती मगवेशव्यंस्त्वम् दृष्ट्वाथ दैत्यहतकेन रसातलान्ते संवेशितां झटिति कूटकिटिर्विभो त्वम् आपातु कानविगणय्य सुरारिखेटान् दंष्ट्राङ्कुरेण वसुधामदधासलीलम् अभ्युद्धरन्नथ दरान् दशनाग्रलग्नामुस्ताङ्कुराङ्कितैवाधिकपीवरात्मा उद्धूतघोरसलिलाज्जलधेरुदञ्चन् क्रीडावराहवपुरीश्वर पाहि रोगात् इति श्रीमन्नारायणीये वराहावतारवर्णनं भूम्युक्तरवर्णनं चेति द्वादशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते ॐ श्री गुरुभ्यो नमः हरिः ॐ ॐ नमो भगवते वासुदेवाय ॐ श्रीकृष्णाय परब्रह्मणे नमः अथ श्रीमन्नारायणीयं द्वादशं दशकं वराहावतारवर्णनं भूम्युद्धरवर्णनं च स्वायम्भुवो मनुरथो जनसर्गशीलः दृष्ट्वा महीमसमये सलिले निमग्नाम् स्रष्टारमापशरणं भवदङ्घ्रिसेवा तुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजा सृजति मय्यवनिर्निमग्ना स्थानं सरोज भव कल्पय तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयंभूः अम्भोरुहाक्ष तव पादयुगं व्यचिन्तीत् हा हा विभो जलमहन्यपिबं पुरस्तात् अद्यापि मज्जति मही किमहं करोमि इत्थं त्वदङ्घ्रियुगलं शरणय्यतोऽस्याम् नासापुटा समभव शिशुकोलरूपी अङ्गुष्ठमात्रवपुरुत्पतितः पुरस्तात् भूयोऽथ कुम्भिसदृशः समृजुम्बद्धास्त्वम् अभ्रे तथाविधमुदीक्ष भवन्तमुच्चैः विस्मेरतां विधिरगात् सह सूनुभिस्वैः कोऽसावचिन्त्य महिमा कितिरुत्थितो मे नासापुटात् किमु भवेदजितस्य माया इत्थं विचिन्तयति धातरिशैलमात्रः सद्यो भवन् किल जगर्जितघोरघोरम् दन्ते निनादमुपकर्ण्य जनस्तपस्थाः सत्यस्थिताश्च मुनयो नुनुवुर्भवन्तम् तत्स्तोत्रहर्षुलमनाः परिणद्य भूयः तोयाशयं विपुलमूर्तिरवातरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधूतरोमा प्रोक्षिप्तवालधिरवाङ्खघोरघोणः तूर्णप्रदीर्णजलदः परिघूर्णदक्ष्णा स्तोत्रोन्मुनीर्शिशिरयन् नवतीरिथत्वम् अन्तर्जलन्तदनुसङ्कुलनक्रचक्रम् भ्राम्यत्तिमिङ्गिलकुलङ्कलुषोर्मिमालम् आविश्य भीषणरवेन रसातलस्थान् आकम्पयन् वसुमतीमगवेशयस्त्वम् दृष्ट्वाथ दैत्यहतकेन रसातलान्ते संवेशितान् झटिति कूटकिटिर्विभो त्वम् आपातु कानविगणय्य सुरारिखेटान् दंष्ट्राङ्कुरेण वसुधामदधासलीलम् अभ्युद्धरन्नथ थरान् दशनाग्रलग्न मुस्ताङ्कुराङ्कितैवाधिकपीवरात्मा उद्धघोरसलिला जलधेरुदञ्चन् क्रीडावराहवपुरीश्वर पाहि रोगात्
इति श्रीमन्नारायणीये वराहावतारवर्णनम् भूम्युद्धरवर्णनं चेति द्वादशं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। ॐ श्री ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं द्वादशं दशकं वराहावतारवर्णनं भूम्युद्धरणवर्णनं च। स्वायम्भुवो मनुरथो जनसर्गशीलः दृष्ट्वा महीमसमये सलिले निमग्नां स्रष्टारमापशरणं भवदङ्घ्रिसेवा तुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजासृजति मय्यविनिर्निमग्ना स्थानं सरोजभव कल्पयतत् प्रजानाम् इत्येवमेष कथितो मनुना स्वयंभू अम्भोरुहाक्ष तव पादयुगं व्यचिन्तीत् हा हा विभो जलमहन्यपिबं पुरस्तात् अद्यापि मज्जति मही किमहं करोमि इत्थं त्वदङ्घ्रियुगलं शरणैयतोऽस्य नासापुटात् समभवः शिशुकोलरूपी वपुरुत्पतितः पुरस्तात् भूयोऽथ कुम्भिसदृशः समजृम्भतास्त्वम् अभ्रे तथा विद्मुदीक्ष भवन्तमुच्चैः विस्मेरतां विदरगात् सहसूनुभिः स्वैः कोसावचिन्त्य महिमा किटिरुत्थितो मे नासापुटात् किमु भवेदचितस्य माया इत्थं विचिन्तयति धातरि शैलमात्रः सद्यो भवन् किल जगर्जितघोरघोरं तन्ते निनादमुपकर्ण्य जनस्तपस्थाः सत्यस्थिताश्च मुनयो नुनुवुर्भवन्तम् तत्स्तोत्रहर्षलमनाः परिणद्य भूयः तोयाशयं विपुलमूर्तिरवातरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधूतरोमा प्रोत्क्षिप्तबालधिरवाङ्मुखघोरघोणः तूर्णप्रदीर्णजलदः परिघूर्णदक्षिणा स्तोतॄन्मुनीन् शिशिरयन्नवतरेथ तत्त्वम् अन्तर्जलं तदनुसङ्कुलनप्रचक्रम् भ्राम्यत्तिमिङ्गिलकुलं कलुषोर्मिमालम् आविश्य भीषणरवेण रसातलस्थान् आकम्पयन् वसुमतीम् अगवेशयस्त्वम् दृष्ट्वाथ दैत्यहतकेन रसातलान्ते संवेशितान् झटिति कूटकिटिर्विभो त्वम् आपातुकान् विगणय सुरारिखेटान् दष्ट्राङ्कुरेण वसुधां सलीलम् अभ्युद्धरन्नथ धरान् दशनाग्रलग्न मुस्ताङ्कुराङ्कित इवाधिकपीवरात्मा उद्धूत घोर सलिला जलधेरुदञ्चन् क्रीडापराहवपुरीश्वर पाहि रोगात् इति श्रीमन्नारायणीये वराहावतारवर्णनं भूम्युद्धरणवर्णनं चेति द्वादशकं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते। ॐ नमो भगवते वासुदेवाय श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं द्वादशं दशकं वराहावतारवर्णनं भूम्युद्धरणवर्णनं च।
स्वायम्भुवो मनुरतो जनसर्गशील दृष्ट्वा महीमसमये सलिले निमग्नाम् स्रष्टारमापशरणम् भवदङ्घ्रिसेवातुष्टाशयम् मुनिजनैः सह सत्यलोके कष्टं प्रजा सृजति मय्यव निर्निमग्ना स्थानं सरोज भव कल्पय सतत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयंभूः अम्बोरुहाक्ष तव पादयुगौ व्यचिन्तीत् हा हा विभो जलमहन्यपिबं पुरस्तात् अद्यापि मज्जति मही किमहं करोमि इत्तन्पदङ्घ्रियुगलं शरणय्यतोऽस्य नासापुटात् समभव शिशुकोलरूपी अङ्गुष्टमात्र वपुरुत्पतितः पुरस्तात् भूयोत कुम्भि सदृशः समजृम्भतास्त्वम् अप्रेतताविदमुदीक्ष्य भवन्तमुच्चैः विस्मेरतां विधिरगात् सहसूनुभिः स्वैः कोसा विचिन्त्य महिमा किटिरुत्थितो मे नासापुटात् किमु भवेदजितस्य माया इत्थौ विचिन्तयति दातरि शैलमात्रः सद्यो भवन् किल जगर्जित घोर घोरम् तन्ते निनादमुपकर्ण्य जनस्तपस्ताः सत्यस्थिताश्च मुनयो नुनुर्भवन्तम् तत्स्तोत्रहर्षुलमनः परिणद्य भूयः तोयाशयौ विपुलमूर्तिरवातरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधूतरोमा प्रोक्षिप्तवा बालधिरवाङ्मुखघोरगोणः पूर्णप्रदीर्णजलदः परिधूर्णदक्ष्णा स्तोत्रन्मुनीन् शिशिरयन्नवतेरितत्वम् अन्तर्जलन् तदनु सङ्कुलनक्रचक्रम् भ्राम्यत्तिमिङ्गिलकुलं कलुषोर्मिमालम् आविश्य भीषणरवेण रसातलस्थान् आकम्पयन् वसुमतीमगवेशयस्त्वम् दृष्ट्वा तदैत्यहतकेन रसातलान्ते संवेशितां झटिति कूटगिटिर्विभो त्वम् आपातुकान् विगणय्य सुरारिखेटान् दंष्ट्राङ्कुरेण वसुधामदथा सलीलम् अभ्युद्धरन्न तदरान् दशनाग्रलग्न पुस्ताङ्गुराङ्कित इवाधि कपीवरात्मा उद्धूत घोर सलिला जलदेरुदञ्जन् क्रीडावराहवपुरीश्वर पाहि रोगात् इति श्रीमन्नारायणीये वराहवतारवर्णनं भूम्युद्धरणवर्णनं चेति द्वादशं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते ओम श्री गुरुभ्यो नमः हरिः ओम ओम नमो भगवते वासुदेवाय ओम श्री कृष्णाय परब्रह्मणे नमः अथ श्रीमन्नारायणीयं द्वादशं दशकं वराहावतारवर्णनं भूम्युद्धरणवर्णनम् स्वायंभुवो मनुरतो जनसर्गशीलः दृष्ट्वा महीमसमये सलिले निमग्नां स्रष्टारमापशरणं भवदङ्घ्रिसेवा तुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजा सृजति मय्यव निर्निमग्ना
स्थानं सरोज भव कल्पय तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयंभूः अम्भोरुहाक्ष तव पादयुगौ व्यचिन्तेत् आहा विभो जलमहन्यबिबं पुरस्तात् अद्यापि मज्जति मही किमहं करोमि इत्थौ त्वदङ्घ्रियुगलौ शरणय्यतोऽस्य नासापुटात् समभवत् शिशुकोलरूपी अङ्गुष्टमात्रवपुरुत्पतितः पुरस्तात् भूयोऽथ कुम्भिसदृशः समजृम्भतास्त्वम् अभ्रे तथाविधमुदीक्ष्य भवन्तमुच्चैः विस्मेरता विधिरगात् सहसूनिभिः स्वैः कोऽसावचिन्त्य महिमा किटिरुत्थितो मे नासापुटात् किमु भवेत् अजितस्य माया इत्थौ विचिन्तयति धातरि शैलमात्रः सद्यो भवन् किल जगर्जित घोरघोरम् तन्ते निनादमुपकर्ण्य जनस्तपस्ताः सत्यस्थिताश्च मुनयो नुरुर्भवन्तम् तत्स्तोत्रहर्षुलमनाः परिणद्य भूयः तोयाशयं विपुलमूर्तिरवातरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधूतरोमा प्रोक्षिप्तवालधिरवाङ्मुखघोरगोणः तूर्णप्रदीर्णजलतः परिघूर्णदक्ष्णा स्तोतॄन्मुनीन शिशिरयन्नवतेरितत्वम् अन्तर्जलन् तदनु सङ्कुलनक्रचक्रम् भ्राम्यत्तिमिङ्गिलकुलं कलुषोर्मिमालम् आविश्य भीषणरवेण तलस्तानु आविश्य भीषणरवेण रसातलस्तानु आकम्पयन् वसुमतीमघवेशयस्त्वम् दृष्ट्वा तदैत्यहतकेन रसातलान्ते संवेशिताञ्जटितिकूटकिटिर्विभो त्वम् आपातु कानविगणय्य सुरारिकेटान् दंश्राङ्गुरेण वसुधा मदधा सलीलम् अभ्युत्तरन्नथ दरान् दशनाग्रलग्नम् उत्ताङ्गुराङ्गितैवाधिकपीवरात्मा उद्धूत घोरसलिला जलदेरुदञ्चन् क्रीडावराहवपुरीश्वर पाहि रोगात् इति श्रीमन्नारायणीये वराहावतारवर्णनम् भूम्युद्धरणवर्णनं चेति द्वादशं दशकं समाप्तम् नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते ॐ नमो भगवते वासुदेवाय ॐ श्रीकृष्णाय परब्रह्मणे नमः अथ श्रीमन्नारायणीयं द्वादशं दशकं वराहावतारवर्णनं भूम्युद्धरणवर्णनं च स्वायम्भुवो मनुरथो जनसर्गशीलः दृष्ट्वा महीमसमये सलिले निमग्नाम् स्रष्टारमापशरणं भवदङ्घ्रिसेवा तुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजा सृजति मय्यवनिर्निमग्ना स्थानं सरोज भव कल्पय तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयंभूः अम्भोरुहाक्ष तव पादयुगं व्यचिन्तेत् आहा विभो जलमहन्यपिबं पुरस्तात् अद्यापि मज्जति मही किमहं करोमि इत्थं त्वदङ्घ्रियुगलं शरणं यथोऽस्य नासापुटा समभव शिशुकोलरूपे अङ्गुष्ठमात्रवपुः उत्पतितः पुरस्तात् भूयोऽथ कुम्भिसदृशः समजृम्भथास्त्वम् अभ्रे तथाविधमुदीक्ष्य भवन्तमुच्चैः विस्मेरता विधिरगात् सहसूनुभिः स्वैः कोऽसावचिन्त्य महिमा किटिरुत्थितो मे नासापुटात् किमु भवेत् अजितस्य माया इत्थं विचिन्तयति धातरि शैलमात्रः सद्यो भवन् किल
किल जगज्जित घोर घोरम् तन्ते निनादमुपकर्ण्य जनस्तपस्थाः सत्यस्थिताश्च मुनयः नुनुवुर्भवन्तम् तत्स्तोत्रहश्वलमनः परिणध्य भूयः तोयाशयं विपुलमूर्तिः अवातरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधूतरोमा प्रोत्क्षिप्तवालधिः अवाङ्मुखघोरघोणः तूर्णप्रदीन जलतः परिघूर्ण दक्षिणा स्तोतॄन् शिशयन् नवतेरितत्वम् अन्तर्जलं तदनुसङ्कुल नक्रचक्रं भ्राम्यत्तिमिङ्गलकुलं कलशोर्मिमालम् आवेश्य भीषणरवेण रसातलस्थान् आकम्पयन् वसुमतीम् अगवेशयस्त्वम् दृष्ट्वाथ दैत्यहतकेन रसातलान्ते संवेशितान् झटिति कूटकिटिर्विभो त्वम् आपातुकान् विगणय्य सुरारिखेटान् दंशाङ्कुरेण वसुधाम् अदधा सलीलम् अभ्युद्धरन्नथ धरान् दशनाग्रलग्न मुक्ताङ्कुराङ्कितैवाधिकपीवरात्मा उद्धूत घोर सलिलाज्जलधेरुदञ्चन् क्रीडावराह वपुरीश्वर पाहि रोगात्। ओमिति श्रीमन्नारायणीये वराहावतारवर्णनं भूम्युद्धरवर्णनं चेति द्वादशं दशकं समाप्तम्। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो हरिः ओम्। ॐ श्री गुरुभ्यो नमः। ॐ नमो भगवते वासुदेवाय। ॐ श्री कृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं द्वादशं दशकं वराहावतारवर्णनं भूम्युद्धरवर्णनं च। स्वायम्भुवो मनुरथो जनसर्गशीलः दृष्ट्वा महीमसमये सलिले निमग्नां स्रष्टारमापशरणं भवदङ्घ्रिसेवा तुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजा सृजति मय्यवनिर्निमग्ना स्थानं सरोजभव कल्पय तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयंभूः अम्भोरुहाक्ष तव पादयुगौ व्यचिन्तीत् हा हा विभो जलमहन्यपिबं पुरस्तात् अद्यापि मज्जति मही किमहं करोमि इत्थं त्वदङ्घ्रियुगलं शरणय्यतोऽस्य नासापुटात् समभव शिशुकोलरूपी अङ्गुष्ठमात्र वपुरुत्पतितः पुरस्तात् भूयोऽथ कुम्भिसदृशः समजृम्भथास्त्वम् अभ्रे तथाविधमुदीक्ष भवन्तमुच्चैः विस्मेरता विधिरगात् सहसूनिभिः स्वैः कोसावचिन्त्य महिमा किटिरुत्थितो मे नासापुटात् किमु भवेदचितस्य माया इत्थौ विचिन्तयति धातरि शैलमात्रः सद्यो भवन् किल जगर्जित घोर घोरम् तन्ते निनादमुपकर्ण्य जनस्तपस्थाः सत्यस्थिताश्च मुनयो नुनुवुर्भवन्तम् तत्स्तोत्र हर्षुलमना परिणद्य भूयः तोयाशयौ विपुलमूर्तिरवातरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधूतरोमा प्रोक्षिप्तवालधिरवामुखघोरघोणः तूर्णप्रतीर्णजलदः परिघूर्ण दक्षिणा स्तोतॄन्मुनीन् शिशिरयन्नवतेरिथत्वम् अन्तर्जलं तदनु सङ्कुलनक्रचक्रम् भ्राम्यति मिङ्गिलकुलं कलुषोर्मिमालम् आविश्य भीषणरवेण रसातलस्थान् आकम्पयन् वसुमती मगवेशयस्त्वम् दृष्ट्वाथ दैत्यहतकेन रसातलान्ते संवेशितान् झटिति कूटकिटीर्विभो त्वम्
आपातुकान् विगणय्य सुरारिखेटान् दंष्ट्राकुरेण वसुधा मदधासलीलम् अभ्युद्धन्नरथरान् दशनाग्रलग्ना मुस्ताङ्कुराङ्कितैवादिकपीवरात्मा उद्धूत घोरसलिलाज्झदेरुदञ्चन् क्रीडावराह वपुरीश्वर पाहि रोगात् इति श्रीमन्नारायणीये वराहावतारवर्णनं भूम्युद्धरवर्णनं चेति द्वादशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते हरिः ओम् हरिः ओम् ॐ नमो भगवते वासुदेवाय ॐ श्रीकृष्णाय परब्रह्मणे नमः अथ श्रीमन्नारायणीयं द्वादशं दशकम् वराहवतारवर्णनं भूमि उद्धरवर्णनं च स्वायम्भुवो मनुरतो जलसर्गशीलः दृष्ट्वा महिम समये सलिले निमग्नाम् षष्ठारमाप शरणं भवदङ्घ्रिसेवा तुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजा सृजति मय्य वनिर्निर्भग्ना स्थानं सरोज भव कल्पय तत्प्रजानाम् इत्येवमेष कथितो मनुषा स्वयंभूः अम्बोरुहाक्ष तव पादयुगौ यचिन्तेत् हा हा विभो जलमहन् न पिबम्बुरस्तात् अद्यापि मज्जति मही किमं करोमि इत्तन्पदङ्घ्रियुगलं शरणय्यतोऽस्य नासा पुरात समभव शिशु कोलरूपी अङ्गुष्ठमात्र वपुरुत्पतितः पुरस्तात् भूयोत कुम्भी सदृशः सम चिम्बतास्त्वम् अम्ब्रे तथा विदमुद्दिश्य भवन्तमुच्चैः विस्मेरतां विदीरघात् सह शूणुभिस्त्वैः कोसावसेद्य महिमा किटिरुद्धतो मे नासा पुटात्थिपु भवेत चितस्य माया विचिन्तयति धातरे शैलमात्रः सत्यो भवन् किल जगजित घोरघोरं तन्ते निदाद उपकर्ण्य जनस्तपस्ताः सत्यस्थिताश्च मुनयो नुनुर्म भवन्तं तत्तोत्रकर्षन् नमनौ परिणन्त्य भूयः तोयाशयो विपुलमूर्तिरवतस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधूररोमा प्रोत्क्षिप्त बालधिरवाङ्ग मुख घोरघोरः दूर्न प्रदीन जलपरिदूर्न दक्षिणः स्तोत्रोन्मुनेन शिशुरयन्नवते रियत्वम् अन्तर्जल तदनु सङ्कुल नक्र वक्र भ्राम्याति महिङ्गिल कुलशोर् विमालम् अविशवीषणरवेन रसादलस्तान् आकम्प्य भयन् वसुमतीमगवेशनयस्त्वम् दृष्ट्वा तैत्य हतकेन रसादलान्ते
संवेशितां झटिति कूटगिरिर्विभो त्वम् आपातुकान विगणय्य सुरारिकेतान् द्रंशाङ्गपुरेण वसुधा मदङ्गा सलीलम् अभ्युद्धरण्य तारन् दशनाग्रलग्न मुस्ताङ्कुराङ्गित इवादि कपिवरात्मा उद्धूत सलिलाञ्चल धेरदञ्च कीडावराग वपुरीश्वर पाहि रोगात् इति श्रीमन्नारायणीये वराग अवतार वर्णनं भूमि उद्धर वर्णनं चेति द्वादश दशकं समाप्तं नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते